यस्मद्विषये विजातिभिः भीतायमानेन सुरः कलाहरेः सृष्टा सुतुष्टा प्रतिशन्ति वाञ्छितम् तद्धेनन्नादसि वीरचेष्टुम् मेन उवाच बालशावत यूयम् वा अधर्मे धर्ममानिनः ये वृत्तिदम् पतिम् हित्वा ध्यानम् पतिमुपासते अवधानन्त्यमी मूढादपरूपिणमीश्वरम् नारविन्दन्ति ते भद्रमिह लोके परत्र च ओ यज्ञपुरुषो नाम यत्र वो भक्तिरीदृशी पूर्तिस्नेहा विदूराणाम् यथा धारे कुयोषिताम् विष्णुर्वीञ्चो गिरिश इन्द्रो वायुर्यमो रविः अध्यन्यो धनदः सोमाक्षितिरिग्भर्वाम् पतिः एते चान्य च विबुधाः प्रभवो भरशापयोः देहे भवन्ति नृपतेः सर्वदेवमयो नृपः तस्मान्मान्तर्भिर्विप्राप्य चित्रमम् गतवत्सराः बलिम् च मह्यम् हरत मत्तोऽन्यकोऽग्रभाक् पुमान्